व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतवृषदैरंशभिप्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। अद्य प्रथमाध्यायस्य तृतीयपादस्य प्रारम्भः। इतः पूर्वं प्रथमपादः नवाह्निकात्मकः सम्पूर्णः सञ्जातः। अनन्तरं द्वितीयः पादः तत्र आह्निकत्रयात्मकः सोऽपि पूर्णतां गतः। अद्य तृतीयः पादः प्रारभ्यते महाभाष्ये। अद्य तृतीयपादस्य प्रथमं सूत्रं वर्तते भूवादयो धातवः। प्रसिद्धमिदं सूत्रं धातुसंज्ञा बोधकं वर्तते। क्रियावाचिनो भ्वादयो धातुसंज्ञाः स्युः इति एतस्य सूत्रस्य वृत्तिः वर्तते। सिद्धान्तकौमुद्यां लघुसिद्धान्तकौमुद्याम् अन्यत्र वा कश्च विचारः एतस्मिन् सूत्रे भवितुमर्हति। यादृशः विचारः अत्र विहितः तादृशः विचारः भाष्यकारं विना कैश्चित् अन्यैः न कर्तुं शक्यते। अतीव सूक्ष्म विचारः अत्र सञ्जातः। एवं भूतानां शब्दानामपि प्रयोगः वर्तते। ये शब्दाः अन्यत्र कुत्रापि तथा नावलोक्यन्ते। अस्तु तावत् कीदृशः विचारः महाभाष्ये समागतः इति तावत् अस्माभिः सर्वैः विचार्यते। प्रथमं प्रश्नः भवति भूवादयो धातवः इति सूत्रमादाय अत्र वकारः वर्तते। वकारस्य का आवश्यकता? किं च प्रयोजनं वर्तते वकारग्रहणस्य तत्र इति तावत् प्रश्नः भवति। कुतोऽयं वकारः? यदि तावत् संहिताया निर्देशः क्रियते वादयः इति भवितव्यम्, अथ असंहिताया भू आदय इति भवितव्यम्। भूवादय इति कथ्यते। अर्थात् तत्र वकारस्य ग्रहणस्य कश्चन प्रयोजन विशेषः नोपलक्ष्यते। यतो हि भूप्रभृतयः धातुसंज्ञाः स्युः इति तावत् अर्थः भवितुमर्हति। तत्र भू आदिः येषां ते भ्वादयः एवं रूपेण अत्र बहुव्रीहि समासः क्रियते। समासे सति संहितायाः सत्त्वात् संहितैकपदे नित्या धातुपसर्गयोः इति नियमस्य सत्त्वात् अत्र भ्वादयः इति भवितव्यम्। चेत् असमासः वाक्यमेव भू आदयः इति उच्यते। तर्हि भू आदयः इति सूत्रस्य स्वरूपं भवेत्। भूवादयः इति स्वरूपं कथम्? अतः भाष्यकारः प्रतिपादयति कुतोऽयं वकारः ये तावत् संहिताया निर्देशः। संहिता कुत्र भवति? समासे। अत्र समासः तत्र संहिता नित्या येन भ्वादयः इति भवितव्यम्।
अथ असंहितया पृथक्तया शब्दानां प्रयोगः तर्हि संहिता न भवति। वाक्यसंहिताया तत्र अनित्यत्वात्। तो अथ असंहिताया पाठः चेत् भू आदयः इति भवितव्यम्। एतस्मिन् विषये कैयटः प्रतिपादयति कुतोऽयं लक्षणाभावं मत्वा कस्मात् निमित्तात् वकारः इति पृच्छति। यदि तावत् संहितया निर्देशः यणादेशेन इकः निवर्तितत्वात् अर्थात् इकः स्थाने यणः सत्वात् अत्र भुवादयः इति भवितव्यम्। अथ असंहितया इति। अथ असंहितया इति कथनं भाष्यकारस्य कथं भवति? अत्र समासस्तु अस्त्येव। चेतद् बहुव्रीहि समासः न क्रियते तर्हि एध प्रभृतीनां समेषां ग्रहणम् अत्र न स्यात्। केवलं भू इत्यस्य उच्चारणस्य तत्र सत्वात् तस्यैव ग्रहणं स्यात्। उच्चरितः शब्दः प्रत्यायको भवति नानुच्चरितः इति सिद्धान्तस्य सत्वात् केवलं भू इत्यस्यैव ग्रहणं स्यात्। भू इत्यस्य अनन्तरम् एधस्पर्धादीनां ग्रहणं भवितुमर्हति। अतः समासस्तु अस्त्येव। चेत् समासः तर्हि संधि संहितैकपदे नित्यानित्या धातु उपसर्गयो नित्या समासे इत्यस्य नियमस्य जागरूकत्वात्। फलतः अत्र अथ असंहितया इति भगवतः भाष्यकारस्य कथनस्य कः आशयः? कथं विकल्पः एवं भूतः तत्र प्रदत्तः भगवता भाष्यकारेण? एतस्य प्रतिपादनं कैयटः कथयति अभ्युपगम्यवादोऽयम् अर्थात् तुष्यतु प्रतिपक्षी न्यायः। यद्यपि सिद्धान्तभाष्यं नास्ति, सिद्धान्तकथनं नास्ति, कथञ्चित् तथा स्वीक्रियेत एवं अभ्युपगम्यवादोऽयम्। न तु एकस्मिन् पदे संहिता अस्ति। एकस्मिन् पदे संहिता तत्र एकस्मिन् पदे असंहिता अस्ति अर्थात् संहिता भावः तत्र एक पदे नास्ति। संहिता भावः नास्ति, संहितास्त्येव सर्वदैव। संहितैक पदे नित्येति वचनात् तस्मात् सर्वथा निर्देशः न संभवति। एवं परमेतत् अभ्युग अर्थात् कथमपि तत्र भू आदेः निर्देशः न भवितुमर्हति। अत्र एवमपि वक्तुं शक्यते कदाचित् यत् भाष्यप्रामाण्यात् अत्र संहिता भाव इति वक्तुं शक्येत। तदपि न। भाष्यप्रमाणादिति वक्तुं शक्यते। यतोहि भाष्यकार अत्र सिद्धान्ततः तथा न ब्रवीति। अत्र संहिता अत्र संहितैक पदे नित्यानित्या धातु उपसर्गो नित्या समासे वाक्यत्वे सविवक्षाम् अपेक्षते इति सिद्धांत विषयेपि किंचित् नागेशभट्टः प्रतिपादयति। स कथयति संहिता नित्यत्वे न एक पदत्वं प्रयोजयति। संहितैक पदे नित्यम्, एक पदे संहिता नित्या इत्यस्मिन् विषये वक्ति एक पदत्वं संहिता नित्यत्वे प्रयोजकं नास्ति। संहितैक पदे नित्यानित्या धातु उपसर्गयोः कथं समास ग्रहणेन एक पद शब्देन अखंड पदस्यैव ग्रहणात्। तत्र समास ग्रहणं यद् वर्तते तो समास ग्रहणेन समस्तः यः शब्दः सः अखंड पदत्वेन गृह्यते।
अतएव एक पदम नाम अखंड पद तत्र तो अखंड पदस्यैव अत्र ग्रहणं भवति। अतएव अग्रे अग्रे इत्यादौ अष्टमिक द्वित्वं सा न नित्या। अग्रे अग्रे चरन्ति नाम तत्र अग्रे अग्रे इत्यत्र द्वित्वमपि भवति, अष्टमिकं द्वित्वं भवति। अतएव एक पदे संहिता नित्या न भवति, किन्तु समासत्वं प्रयोजकं भवति। तत्र समासः भवति इति कृत्वा तत्र संहिता भवति। एवं स्थित तथापि अनेन एकदेशेन उक्त श्लोक ग्रहणात् न दोषः, अर्थात अत्र दोषः न भवति। एक पदे एकस्मिन् पदे इत्यर्थः। एवं एक पदेन अत्र प्रयोजकं न भवति इति पूर्वं प्रतिपादितं, तथापि इत्यनेन तस्य प्रतिपादितं यत्र अनेन एक देशेन उक्त ग्रहणात् अत्र न दोषः, अर्थात एक पदेपि संहिता नित्या भवति। एक पदात्मकं यत् स्वरूपं तत्रापि संहिता नित्यता अग्रे अग्रे इत्यत्र भवति। समास ग्रहणे अखंड पदस्य ग्रहणं भवति, न अखंड पदस्य तत्र ग्रहणं क्रियते। अत्र यः आक्षेपः प्रदत्तः इति वकार ग्रहणस्य किं प्रयोजनं तस्य समाधानं वदति भाष्यकारः। अतः उत्तरं पठति इति पदे। किम् उत्तरं पठति? भुवादीनां वकारोऽयं मंगलार्थ प्रयुज्यते। अर्थात भ्वादयो धातवः इत्यत्र वकारः यः वर्तते स मंगलार्थः प्रयुज्यते। अत्र अनेके प्रश्नाः उद्भाविताः भवन्ति। यत् भाष्यकारः अत्रापि वक्ति अन्यत्रापि वक्ति। यथा अत्र कथयति मांगलिक आचार्यो महतः शास्त्रौघान् मंगलार्थं वकारम आगमं मंगलार्थं वकारम आगमं प्रयुक्ते मंगलादीनि मंगलमध्यानि मंगलान्तानि शास्त्राणि प्रथन्ते वीरपुरुषाणि भवन्ति आयुष्मत्पुरुषाणि च धेतारस्य मंगलयुक्ताः यथा स्युः। मांगलिकः आचार्यः पाणिनिः। अत्र आचार्यपदेन पाणिनेः ग्रहणं। तो मांगलिकः आचार्यः पाणिनिः महतः शास्त्रौघस्य अष्टाध्यायात्मकस्य एतस्य व्याकरणशास्त्रस्य मंगलार्थं वकारम आगमं प्रयुक्ते। अत्र वकारम आगमम्, अत्र आगम पदेन वकारस्य ग्रहणं भवति। कः आगमः इति पश्चात् कथयिष्यामि। मंगलादीनि मंगलमध्यानि मंगलान्तानि शास्त्राणि च प्रथन्ते वीरपुरुषाणि भवन्ति आयुष्मत्पुरुषाणि च अध्येतारश्च मंगलयुक्ता यथा स्युः। तो मंगलादीनि मंगलमध्यानि मंगलान्तानि पूर्वम् अत्र विचारः क्रियते। अनेके आक्षेपाः अत्र भवन्ति प्रतिपक्षिणां। तत्र किञ्चित् समाधानम् अत्र प्रेक्ष्यते। भुवादयो धातवः इति सूत्रं ग्रन्थस्य आदौ नास्ति, न च मध्ये वर्तते, न चान्ते वर्तते। अत्र मंगलार्थत्वं कथं स्यात्? भाष्यकारः स्वयमेव ब्रवीति मंगलादीनि मंगलमध्यानि मंगलान्तानि च शास्त्राणि प्रथन्ते। अत्र समाधानत्रयं भवितुमर्हति। प्रथमं समाधानं यत् श्रौतं मंगलं तत्र पाणिनिः वृद्धिरादैच इति सूत्रे वृद्धिपदम् आदाय उक्तवान्। किन्तु अधुना यावत् आगमिकं मंगलं नैवाचरितवान्। अतः प्रसंगात्
धातु संज्ञा प्रसंगात अत्र वकारम आगमिकम मंगलम मत्वा अत्र पठितवान् इति एकं समाधानम्। अपरं समाधानं वर्तते यत् प्रत्येकं सूत्रमपि शास्त्रं भवति। अतः एतस्मिन् सूत्रे एतस्य वकारम् आगमिकं मत्वा तत्र मंगलाचरणं भवति। एवं रीत्या मंगलादीनि मंगलमध्यानि मंगलान्तानि च एतस्यापि पंक्तेः तत्र स्वरूपं घटयितुं शक्यते। तृतीयं समाधानम् एतत्सूत्रम् एतस्य प्रथमाध्यायस्य तृतीयपादस्य आदिमं सूत्रं वर्तते इति कृत्वा वकारस्य पाठात् यद्यपि तस्य अन्यत् प्रयोजनं वर्तते तथापि मंगलमपि प्रयोजनं भवितुमर्हेत्, तत्रापि आगमिकं मंगलं भवितुमर्हेत्। अपि च भू इत्यस्य पाठः, भूः इत्यत्र भूर् इति महाव्याहृतेः एकदेशं भू इत्यादाय भू इति महाव्याहृतिः तत्र श्रौतः भूशब्दः भूर्भुवः स्वः एवं रूपेण वेदे पठितं वर्तते। गायत्री मन्त्रस्य आदौ एतासां तिस्राणामपि महाव्याहृतीनां पाठः तेन श्रौत्रं स्वरूपं वर्तते। श्रौत्रेणैव सह आगमिकं स्वरूपमपि वकारस्य वर्तते। इति कृत्वा उभयोः शब्दयोः मंगलत्वं सिद्ध्यति अनया। इत्थं तृतीयं समाधानं भवितुमर्हति। अतएव भाष्यकारः मांगलिकः आचार्य महतः शास्त्र उभस्य मंगलार्थं वकारम् आगमं प्रयुक्ते। अत्र वकारस्य आगमत्वं कथम्? तत्र ये आगम ग्रन्थाः वम लम शम इत्यादि रूपेण तत्र वम इति अमृत विरूपस्य बीजस्य अमृत बीजस्य तत्र तथा पाठः वर्तते। तस्य आगमशास्त्रे तन्त्रशास्त्रे अतीव महत्त्वं वर्तते इति कृत्वा तत्र भगवता भाष्यकारेण आगमिकं मंगलं मत्वा वकारम् आगमं प्रयुक्ते इति समाहितम्। फलतः वकारागम प्रयोजन रूपस्य मंगलस्य प्रथमवारेणैव प्रयुक्तत्वात् तत्र मंगलत्वं ग्रन्थस्य सिद्ध्यति। अपि च अयमपि पादः तृतीया तत्र प्रथमाध्यायस्यैव वर्तते। तर्हि प्रथमाध्यायः यः वर्तते सः आदिमः। तत्र प्रथमाध्यायस्य प्रथमपादे वृद्धिरादैच इत्यस्य तत्र उच्चारणं वर्तते। एवमेव तत्र द्वितीये पादे तावत् गाङ्कुटादिभ्यो इणिङ्गित् इति सूत्रस्य पाठः। तत्र गा इति पदेन अपि कश्चन मंगल विशेषः वक्तुं शक्यते अथवा नैव वक्तुं शक्यते। तथापि आगमिकस्य मंगलस्य कुत्रापि अभावात् पूर्वसूत्रेषु अधुना एतस्मिन् सूत्रे वकारः अमृतबीजरूपेण अत्र मंगलार्थं प्रयुक्तः इति मत्वैव भगवता भाष्यकारेण अत्र उक्तं। मांगलिकः आचार्यः महतः शास्त्रस्य मंगलार्थं वकारम् आगमं प्रयुक्ते। मंगलादीनि मंगलमध्यानि अत्र मंगलादित्वं शास्त्रस्य कथं भवति?
मंगलमध्यत्वमपि नास्ति, मंगलान्तस्य तु कथैव नास्ति। मंगलान्तत्वं तु अष्टमाध्याये भवेत्, मंगलमध्यत्वमपि तत्र पंचमाध्यायस्य प्रथमपादे भवेत्। अत्र तु प्रथमाध्यायस्य द्वितीयपादः। मंगलादित्वमपि नास्ति शास्त्रे, मंगलमध्यत्वमपि नास्ति, अर्थात शास्त्रस्य आदित्वमपि नास्ति, मध्यत्वमपि नास्ति, अन्तत्वमपि नास्ति। कथं मंगलादीनि इति कथनम् अत्र भगवता भाष्यकरस्य तत्र चरितार्थो भवति। तत्र यथा प्रथम उक्तम् अस्माभिः यत् यद्यपि ग्रन्थस्य आदित्वं नास्ति, किन्तु अध्याय दृष्ट्या तत्र आदित्वं वर्तते। प्रथमाध्याये एव एतस्य पादस्य सत्त्वात् फलतः अत्र वकारस्य मंगलत्वं प्रतिपादयितुं शक्यते इति मत्वैव भगवता भाष्यकारेण अत्र आगमिकं मंगलं विधातुम् अत्र वकारस्य पाठः भगवता पाणिनिना कृतः इत्येवं विचारितवान् भगवान् भाष्यकारः। अस्तु तावत्। अधुना एतस्मिन् विषये नोच्यते। अत्र अपरं प्रयोजनं भाष्यकारः पृच्छति, अथ आदिग्रहणं किमर्थम्? आदिग्रहणस्य किं प्रयोजनं वर्तते तस्मिन् सूत्रे? भूवादयः आदि इति वर्तते। कथम् आदिग्रहण विषये अत्र प्रश्नः? तत्र उच्यते यदि तावत् पठ्यन्ते नार्थः आदिग्रहणेन, अर्थात येषां सूत्रे पाठः तावन्तः एव गृह्यन्ते चेत् तर्हि आदिग्रहणस्य प्रयोजनमेव नास्ति। अत्र भूमात्रमेव अपेक्षते ग्रहणाय चेत् भुवादिव धातुः इति सूत्रे, तर्हि आदिग्रहणस्य प्रयोजनं नास्ति। तत्र प्रश्नः भवति, किम् एवं भूतः आचारः पाणिनिना स्वशास्त्रे आचरितो वा? उच्यते अवश्यमेव। अन्यत्रापि हि अयं पठन् आदिग्रहणं न करोति। अर्थात यत्र अन्यत्रापि यत्र सूत्र घटकेषु शब्देषु तत्र धातूनां पाठः भवति, तत्र आदिग्रहणं न करोति भाष्यकारः सूत्रकारः। क्व अन्यत्र, अर्थात क्व कुत्र अत्र एवं भूतः पाठः यत्र आदिग्रहणं नास्ति? प्रयोजनं वदति, उदाहरणं वदति भाष्यकारः। मृड मृद गुध कुश क्लिश वद वसः त्वा विधायकं सूत्रम्। अत्र येषां धातूनां ग्रहणं तेषां समेषामपि धातूनाम् अत्र पाठः वर्तते। एभ्यः धातुभ्यः त्वा प्रत्ययः भवति एवं रूपेण। तो अत्र आदिग्रहणं न कृतं वर्तते। एवमेव धातुसंज्ञा विधानाय चेत् सूत्रं वर्तते। एतद्धातोः धातुसंज्ञा विधातव्य इति कृत्वा अत्र स्वयमेव तत्र स्यात्। यतो हि उच्चरितः एव शब्दः प्रत्यायको भवति नानुच्चरितः इति सिद्धान्तस्य सत्त्वात् एतत् शब्दः एव अत्र उच्चरितः, फलतः तस्यैव धातुसंज्ञा स्यात्। आदिग्रहणस्य किं प्रयोजनम् इति प्रश्नः भवति। अथ न पठ्यन्ते नतराम् अर्थः आदिग्रहणेन। अत्र एकः नूतनः शब्दः अत्र प्रयुक्तः, नतराम् इति। अत्र न इति अव्ययपदम्, तस्मात् अत्र तरप् प्रत्ययः। अनन्तरम् एकं सूत्रं वर्तते, तत्र किमेतिङव्यया अव्ययघादां वद्द्रव्य प्रकर्षे इति सूत्रेण तरप् इत्यस्य अनन्तरम् आम् प्रत्ययस्य विधानं भवति। एवं रीत्या अत्र नतराम् इति शब्दः, नतराम् इत्यस्य अतिशयेन निषेधः। नतराम् अर्थः अर्थात् अतिशयेन एतस्य प्रयोजनम् आदिग्रहणस्य नास्ति इत्यर्थः।
इति नतराम शब्दस्य अत्र प्रयोगः अत्र वर्तते। नहि अपठिताः शक्या आदिग्रहणेन विशेषयितुम्, अर्थात येषां पाठः नास्ति तेषाम् आदिग्रहणेन तेषां विशेषयितुं न शक्यते, अर्थात तेषां ग्रहणमेव न स्यात्। फलतः अत्र आदिग्रहणस्य किं प्रयोजनम् इति दृढेन प्रश्नः। अत्र कैयटः किञ्चित् एतस्मिन् विषये विचारयति। नार्थ इति प्रतीकमादाय स कथयति भुवादीन् पठित्वा ते धातवः इति वक्तव्यम्, अर्थात भुवादयः ये सन्ति तेषां पाठं विधाय ते धातवः इति वक्तव्यम्, यथा ते तद्राजाः इति उक्तं वर्तते। चेत् तेषां तथा पाठः वर्तते, एते धातवः भवन्ति, तर्हि पाठे गतार्थत्वादेव तत्र आदिग्रहणस्य प्रयोजनं नास्ति। अविद्यमाने पाठे असम्बन्धः अतः स्वयमेव ग्रहणं न स्यात् अन्येषाम्, अतएव अत्र प्रतिषेधः अत्र कथितः। प्रतिषेधे प्रतिषेधः प्रकर्षः, अतिशयः प्रतिषेधः, अतिशयः न इति नतराम्, अतएव एतस्य अर्थः प्रदीपकारेण कृतः वर्तते, प्रतिषेधः प्रकर्षः नतराम् इत्यस्य। सम्बन्धाभावेत्यन्तमेव अकरणम् इत्यर्थस्य प्रतिपत्तये निर्दिष्टः। सम्बन्धाभाव अत्यन्तमेव सम्बन्धाभाव इत्यर्थः, अर्थात कथमपि आदिग्रहणस्य अत्र प्रयोजनं न तत्र सिद्धं भवति, एवं रूपेण मत्वा अत्र तादृशः प्रयोगः भगवता भाष्यकारेण कृतः वर्तते। यदि तर्हि सिद्धे सति यद् आदिग्रहणं करोति तद् ज्ञापयति आचार्यः अस्ति च पाठः बाह्यश्च सूत्रात् इति। अत्र सिद्धे सति यदि आदिग्रहणं करोति सूत्रकारः, तेन आदिग्रहणेन सह ज्ञापयति अस्ति च पाठः बाह्यश्च सूत्रात्, अर्थात् सूत्रात् बाह्य एतेषां भूवादीनां पाठः वर्तते। अनेन सूच्यते सूत्रपाठः एव भगवता पाणिनिना विरचितः, अपि धातुपाठो विरचितः, गणपाठोऽपि विरचितः, अनेन सिद्ध्यति। अतएव अस्ति च पाठः बाह्यश्च सूत्रात् इति। किमेतस्य ज्ञापने प्रयोजनम्, अर्थात यत् आदिग्रहणेन ज्ञाप्यते अस्ति च पाठो बाह्यस्य सूत्रात् इत्यस्य ज्ञापनस्य प्रयोजनं किमस्ति? उच्यते पाठेन धातु संज्ञा इत्येतत् उपपन्नं भवति, अर्थात ये भू एध स्पर्ध प्रभृतयः सन्ति तेषां समेषां धातु संज्ञा भवति, पाठ तद् धातु संज्ञा एतेषाम् उत्पन्न भवेत् इति कृत्वा तत्र आदिग्रहणं तथा क्रियते। अनेन आगतं यत् अत्र आदिपदेन धातु पाठे पठितानां समेषां धातु संज्ञा विधानार्थम् अत्र आदिग्रहणं कृतं वर्तते इति स्पष्टं भवति। अत्र भ्वादिगणपठितत्वं नाम किम्? भ्वादिगणपठितानुपूर्वीमत्वम्, भ्वादिगणपठितत्वम् इत्यस्य तात्पर्यं वर्तते। यतोहि उच्चरितः शब्दः प्रत्यायको भवति नानुच्चरितः इति नियमः। प्रत्युच्चारणे शब्दो विद्यते इत्यपि नियमः। तो भ्वादिगणे येषां पाठः वर्तते ते अन्याः ये च अस्माभिः उच्चार्यन्ते ये च धातवः ते धातवः अपि अन्ये वर्तन्ते।
इति कृत्वा तत्र तेषां भुवादिगण पठितत्वं नास्ति। व्यक्तिशः भिन्नत्वात् यद्यपि आकृतिरेकैव तथापि तेषां भिन्नता वर्तते उच्चारणभेदात्। यथा एकस्यैव चित्रस्य तत्र अनेकानि तेषां तत्र स्वरूपं भवति, अनेकाः प्रत्ययाः भवन्ति। तत्र व्यक्तेः स्वरूपं सर्वेषु चित्रेषु एकमेव भवति, तथापि पंचचित्राणि 10 चित्राणि इति व्यवहारः भवति। एवमेव शब्दोच्चारण विषये अपि प्रत्युच्चारण शब्दो विद्यते इति नियमः। अतः भुवादिगणे ये पठिताः धातवः सन्ति ते भिन्नाः, अस्माभिः उच्चरिताः ये धातवः सन्ति ते भिन्नाः। येषां पाठः तयैव तत्रैव भुवादिगणपठितत्वं वर्तते, अत्र च नास्ति। फलतः एतेषां धातुसंज्ञा कथं भवितुमर्हेत् भुवादिगणे अपाठात्। अतएव अत्र कश्चन धर्मः स्वीक्रियते। कश्चन धर्मः भुवादिगण पठितानुपूर्वी मत्तरूपः धर्मः। भुवादिगणे पठिता या आनुपूर्वी, आनुपूर्वीनां वर्णसन्निवेशः वर्णक्रमः, तादृशे वर्णक्रमः यस्मिन् अस्माभिः उच्चरिते शब्दे वर्तते, तत्र तादृश वर्णानुपूर्व तत्र गणपठितानुपूर्वी मत्वस्य धर्मस्य तत्र सत्त्वात् तत्रापि गणपठितत्वम् आयाति। यथा या प्रापणे इति धातुः, या इति यत् शब्दात् स्त्रीत्वविषयं टापि सति या इति रूपं भवति यत् शब्दस्य। या स्त्री इत्यत्र प्रयुक्ता या शब्दः। तत्रापि या प्रापणे धातु इत्यत्रापि यकारोत्तरम् अकारत्व इति रूपा अनुपूर्वी तत्र वर्तते। अत्रापि टापि सति या इति यः शब्दः अत्रापि यकारोत्तर आकारत्वम् इत्यानुपूर्वी यत्र वर्तते। फलतः एतस्यापि धातुसंज्ञा भवितुमर्हति। एवं वागतिगन्धनयोः इति वा धातुः, वाति वातः वान्ति इति रूपं तस्य चलति। एवं वा इति अव्ययपदं विकल्पार्थकः वा शब्दः वर्तते, निषेधार्थकः वा शब्दः वर्तते। अत्र वा इति शब्दस्यापि वा इति शब्देपि वकारोत्तरम् आकारत्व रूपा आनुपूर्वी यत्र वर्तते, तादृश आनुपूर्वी मत्तरूप धर्मस्य वा इत्यत्र सत्त्वात् एतस्यापि धातुसंज्ञा भवितुमर्हति। अतएव अत्र प्रश्नः भवति पाठेन धातुसंज्ञायां समान शब्द प्रतिषेधः। पाठेन धातुसंज्ञा अर्थात भुवादिगण पठितानुपूर्वी मत्तरूपस्य धर्मस्य यत्र स्थितिः तस्य सर्वस्य धातुसंज्ञा भवति। यथा वागतिगन्धनयोः इति धातुपाठे पठितः। अस्माभिः एव वा गतिगन्धन अर्थबोधकः वा इति शब्दः यः प्रयुज्यते, तत्र तादृशस्य वकारोत्तर आकारत्व रूपानुपूर्व्याः तत्र सत्त्वात् अत्र धातुत्वं तिष्ठति। तथैव विकल्पार्थके व शब्देपि स्यात्। तत्र एतेषां वारणं कथं भवितुमर्हति इति प्रश्नः। पाठेन धातुसंज्ञां समानशब्दानां प्रतिषेधः इति प्रतिषेधो वक्तव्यः इति। कथं या इति धातुः या इति आवन्तः, वा इति धातुः वा इति निपातः, नु इति धातुः नु इति प्रत्ययः निपातश्च। नु इति प्रत्ययोऽपि भवति। यथा श्नु इति प्रत्ययः, शृणुचि इति प्रत्ययः, एते तत्र
अनुबंध विनिर्मुक्तस्यैव विधानसत्वात् नु इत्येव तिष्ठति। तो नु इति प्रत्ययोपि वर्तते। नु इति निपातो निषेधार्थकः नु निश्चयात्मकः निश्चयबोधकः नु इति निपातः। एवं नु इति धातु। तो नु इति धातु इत्यस्य धातु संज्ञा तु इष्टैव, किन्तु नु इति प्रत्ययस्य नु इति निपातस्य धातु संज्ञा इष्टा नास्ति। फलतः तत्रापि दोषः स्यात्। एवं दिव इति धातुः दिव इति प्रातिपदिकम्। द्यौः द्यावौ द्यावः, द्यौः दिवौ दिवः इति रूपम्। द्यौः दिवौ दिवः, दिव औत् इति सूत्रेण वकारस्य औ इति स्थाने यणि सति स्वादिकारे सति द्यौः इति रूपं भवति। द्यौः दिवौ दिवः इति रूपं भवति। तो अत्र अदिव्य इति धातु दिव्यते दिव्यतः दिव्यन्ति इति रूपं प्रचलति तस्य। तो दिव्य इति धातु दिव्य इति प्रातिपदिकम्। दकारोत्तर इकारोत्तर वकारत्व रूपा या अनुपूर्वी स यथा दिव इति धातौ वर्तते तथैव दिव इति प्रातिपदिकेऽपि वर्तते। फलतः तस्यापि धातु संज्ञा स्यात्। अतः एतदर्थं कश्चन अपरोऽपि तत्र विचारः करणीयः यत्र एतेषां धातु संज्ञा न भवेत्, धातु पठिता नामेव स्यात्। केवलं भ्वादिगण पठितत्वं धातुत्वम् इत्येव स्वीक्रियते। तो यत्र यत्र भ्वादिगण पठितानि पूर्वमत्ता वर्तते तेषां समेषां धातु भिन्नानामपि प्रातिपदिक संज्ञा बहुत्वमर्हेत् इति प्रश्नः। अत्र पुनः अपि प्रश्नः भवति, किञ्च स्याद् यद् एतेषामपि धातु संज्ञा स्यात्। भवतु नाम एतेषां धातु संज्ञा का हानि। या इति आबन्तस्यापि धातु संज्ञा स्यात्, वा इति निपातस्यापि स्यात्, नु इति प्रत्ययस्य निपातस्यापि स्यात्, दिव् इति प्रातिपदिकस्यापि स्यात्। का हानि। भवतु नाम धातु संज्ञा। उच्यते धातुरित्यव्यदादीनाम् उदुपत्तिः प्रसज्येत चेत् एतेषां धातु संज्ञा स्यात्। तो तव्यतव्यानियरः तव्यतव्यानियरः इति सूत्रेण अत्र तव्यत् प्रत्ययः स्यात्, तव्य प्रत्ययः स्यात्, अनियर् प्रत्ययः स्यात्, केलिवर् प्रत्ययः स्यात्। अन्य ये प्रत्ययः तत्तत् उद्दिश्य तत्तत् धातुम् उद्दिश्य विधीयन्ते तेषां समेषामपि अत्र आपत्तिः स्यात्। अत्र तव्यदादीनाम् आदिपदेन अन्येषामपि ग्रहणं भवति कृत्वा एतेषां समेषाम् उत्पत्तिः प्रसज्येत नाम एतेषां विधानं स्यात्। यतोहि उत्पत्तिर्न भवति, वर्णानाम् उत्पत्तिर्न भवति, विधानं भवति। अत एव व्याकरणशास्त्रे स्मृतिशास्त्रं कथ्यते। तत्र तथा स्मृतिः सैषा व्याकरणस्मृतिः, स्मृतिपदेन एतस्य कथनं भवति। अत्र उत्पत्तिर्नाम विधानं स्यात् इत्यर्थः। उत्पत्ति स्यात् अर्थात् अपूर्वस्य कार्यस्य तत्र विधानं स्यात्। यत् उत्पत्तौ अपि अपूर्वता भवति। यस्य कस्यापि उत्पत्तिर्भवति तत्र अपूर्वमेव तस्य स्वरूपम् आयाति। तो अपूर्वस्वरूपसत्तारूपं तत्र स्वरूपमादाय अत्र उत्पत्ति इति शब्दः अत्र प्रयुक्तः वर्तते। एवं एतस्य समाधानं भवितुमर्हति। अन्यथा अत्रापि यतोहि शब्दानां नित्यत्वस्वीकाराद् वैयाकरणैः उत्पत्ति इति कथनेन तत्र स्वरूपं तस्य सिद्धान्तस्य भङ्गापत्तिः स्यात्। उच्यते नैष दोषः साधने तव्यदादयो विधीयन्ते साधनं च क्रियायाः क्रियाभावात् साधनाभावात्। अर्थात् तव्यतव्यानियरः एतेषां यद् विधानं भवति तत्र साधने भवति। तत्र तयोरेव कृत्यर्थफलार्थाः इत्युक्तं वर्तते। अर्थात् भावे कर्मणि च तव्यदादीनां तव्यादीनां तत्र विधानं भवति। भावे भवति, कर्मणि भवति। अन्ये प्रत्ययाते कर्तरि भवति। यथा णौ दृशौ
कर्तरि भवति। एवं ल्युट् प्रत्यय करणाधिकरणयोश्च करणे अधिकरणे घय प्रत्यय करणे भवति, कर्मणि अपि भवति, भावी अपि भवति। एवं भूतानाम् अकर्तरि च कारके संज्ञायां सर्वेषु कारकेषु तत्र कर्तृभिन्ने कारकेषु कर्तृभिन्नेषु कारकेषु तत्र अनेन घय प्रत्ययस्य विधानं भवति। एवं रीत्या तत्र साधने साधनं नाम कारकम् साधने कारके तव्यदादयो विधीयन्ते आदिपदिन समेषामपि तत्र तृतीयाध्याय विहितानां कृतप्रत्ययानां ग्रहणं भवति। अत्र तव्यत् प्रत्ययः स्वस्य स्वेतरस्य च बोधकः स्वबोधकत्वे स्वेतरबोधकत्वम् उपलक्षणत्वम् इति रीत्या अत्र उपलक्षणम् इति भवति। साधनं च क्रियायाः साधनं कस्य भवति क्रियायाः साधनं भवति। तो अत्र क्रियात्वं नास्ति। यथा दिव्यति अत्र दिव्य इति धातौ वर्तते साधनत्वं क्रियात्वं यथा च अभागतिगन्धनौ इति इत्यत्र वर्तते या प्रापणे इत्यत्र वर्तते णु स्तुतौ इत्यत्र वर्तते तथा अत्र नास्ति। साधनाभावात् एतेभ्यः निपात प्रातिपदिकेभ्यः अत्र तव्यदादीनां विधानं संभवं नास्ति इति न तु कश्चन दोषः। क्रियाभावात् साधनाभावः साधनाभावात् सत्यामपि धातुसंज्ञां तव्यादयो न भविष्यन्ति। तो धातुसंज्ञां सत्यामपि साधनाभावात् तव्यादादयः भविष्यन्ति इति यः दोषः भवद्भिः दत्तः सोऽपि दोषः निराकृतः। तत्र तेषां तत्तत् प्रत्ययादि विधायकानां शास्त्राणाम् अत्र प्रवृत्तिरेव न स्यात्। अत्रोच्यते भवतु नाम तव्यदादीनां दोषः न भवितुमर्हति किन्तु इदं तर्हि याः पश्यति अत्र या इति आवन्तः शब्दः द्वितीया बहुवचने या इति रूपं भवति। या ये याः यां ये याः याः पश्यति। तो या इति शब्दात् यदा शस् विभक्ति या अस् इत्यवस्थायाम् अत्र धातुसंज्ञा चेत् या इत्यस्य भवति तर्हि आतो धातो इति सूत्रेण आकारस्य लोपे कृते सति यः इति रूपं स्यात्। यथा विश्वपा विश्वपो विश्वपाः विश्वपं विश्वपां विश्वपो विश्वपः इति भवति। एवम् अत्रापि यः इति रूपं स्यात्। अत्र आतो धातो इति लोपः प्रसज्येत उच्यते नैष दोषः अत्र दोषः न भवति। अनापः इति इत्येवं निषेधस्य यतोहि अत्र अनापः इत्युच्यते। तो यः आप भिन्नः वर्तते तस्यैव लोपः भवति। यः आप भिन्नः तत्र नास्ति तस्य लोपः न भवितुमर्हति। अनापः इति निषेधः प्रसज्यते उच्यते। तर्हि अत्र किं करणीयम् उच्यते भवतु नाम या इत्यत्र दोषः नास्ति किन्तु वा गतिगन्धनयोः यथा धातु तथैव वा विकल्पकार्थकः यः वा शब्दः तत्र दोषः स्यात्। अस्य तर्हि वा शब्दस्य निपातस्य अधातुरिति प्रातिपदिक संज्ञायाः प्रतिषेधः प्रसज्येत। यतोहि ये निपाताः सन्ति तेषामपि प्रातिपदिक संज्ञा भवति। अर्थवधातुरप्रत्ययः प्रातिपदिकः इति सूत्रेण वा इत्यस्य चेत् प्रातिपदिक संज्ञा स्यात् नारायण धातु संज्ञा स्यात् विकल्पकार्थस्य वा शब्दस्य तर्हि अर्थवधातुरप्रत्ययः प्रातिपदिकः इति सूत्रेण तस्य प्रातिपदिक संज्ञैव न स्यात् यतो धातु भिन्नत्वाभावात्। चेत् प्रातिपदिक संज्ञा न स्यात् तर्हि स्वाद्युत्पत्तिरपि स्यात्।
अतएव उच्यते भाष्यकारेण अथ तर्हि वा शब्दस्य निपातस्य अधातुरिति प्रातिपदिक संज्ञायाः प्रतिषेधः प्रसज्यते अप्रातिपदिकात् स्वादित्पत्तिर न स्यात् स्वादित्पत्तिर न भवतुमर्हति। भाष्यकारः कथयति अयं दोषः नास्ति स्वयमेव समाधाति। भाष्यकारस्य काचन एवं भूता शैली वर्तते यत् प्रश्नान् स्वयमेव उत्थाय तेषां समाधानम् अपि ददाति। अतएव भाष्यकारस्य शैली प्रसन्ना अपि वर्तते गभीरा अपि वर्तते। एवं बहुताः अपि तत्र अर्थाः ये अतीव गभीराः वर्तन्ते तेषां तत्र ज्ञानं सरलया पद्धत्या न भवितुमर्हति। अधिकं तत्र ज्ञानं करणीयं भवति। अस्तु नैष दोषः निपातस्य अनर्थकस्य प्रातिपदिकत्वं चोदितं तत्र अनर्थग्रहणं न करिष्यते। अनर्थकस्य निपातस्य प्रातिपदिकत्वं चोदितं तत्र अनर्थग्रहणं न करिष्यते। यतोहि निपातस्य च अनर्थकस्य इति वार्तिकं भवति यत् अनर्थक निपातस्यापि धातुसंज्ञा भवति। तत्र महाभाष्ये विचारितः यत् निपातस्य कथं संज्ञा स्यात् तो हि यत् अर्थवान् वर्तते तस्य तु प्रातिपदिक संज्ञा भवितुमर्हति। यतो धातु भिन्नं प्रत्यय भिन्नं प्रत्यांत भिन्नम अथवा शब्द स्वरूपं प्रातिपदिक संज्ञं स्यात् इति सूत्रार्थः। तर्हि अनया रीत्या ये अर्थवन्ताः शब्दाः वर्तन्ते तेषां धातुसंज्ञा स्वयमेव स्यात्, किन्तु अधिपरि अनर्थकौ एव रूपेण ये अनर्थक निपाताः सन्ति तेषां प्रातिपदिक संज्ञा कथं स्यात्। तदर्थं भगवता भाष्यकारेण तत्र अथ च कात्यायनेन वार्तिकं तत्र उपात्तं निपातस्य अनर्थकस्य प्रातिपदिकत्वम् इति वार्तिकं तत्र लिखितं। तस्यैव स्मरणम् अत्रापि विदधाति भाष्यकारः। निपातस्य अनर्थकस्य प्रातिपदिकम् इत्यतः अनर्थकम् इति पदं न देयम्, केवलं वार्तिक स्वरूपं स्यात्। निपातः प्रातिपदिकम् स्वतंत्रतया एतत् वार्तिकं भवेत्। निपातः प्रातिपदिकम् यः कश्चन निपातः सार्थको भवेत् अनर्थको भवेत् तस्य प्रातिपदिक संज्ञा भवति। फलतः अत्रापि प्रातिपदिकत्वं स्यात् न कश्चन दोषः धातु संज्ञायां जातायाम्। उच्यते इदं इह तर्हि त्रस्नु इति। अत्र धातोः श्नु प्रत्यय कृते सति अत्र त्रस्नु इति रूपं वर्तते। अत्र णु स्थितौ इति इत्यत्र अत्र त्रस्नु इत्यत्र यः प्रत्ययः नु इति तस्य प्रातिपदिक संज्ञा स्यात्। किं स्यात्? धातु संज्ञायां जातायाम् अचिष्ट धातु ह्रुवां योर् योङौ इति सूत्रेण अत्र उमगादेशस्य अत्र विधानं भवितुमर्हति। एतस्मिन् विषये कैयटः एतस्य व्याख्यानं विदधाति। ननु णु धातुषु पठितः न चास्य तेन सारूप्यं नैष दोषः प्रयो नु शब्द एव धातु तेन चास्य सारूप्यं वस्तु यद्यपि चायं सानुबन्धकः तथापि धातुषु अननुबन्धक परिभाषा कैश्चिन्नाश्रियते अथवा उपलक्षणार्थम इदं तेन स्थाणु वेणु इत्युदाहरणम्। अत्र अयं विचारः कैयटेन कथं प्रयुक्तः तस्य
तात्पर्यम् इदमेव अस्ति यत्र णु इति विषये विचारः क्रियते। धातुपाठे तावत् किमस्ति यत् तत्र णु इति धातुः पठितः, णु इति धातुरपि पठितः। तो णु इति यह दीर्घान्तः यह धातुः सः तावत् तुदादिगणे पठितः वर्तते। णु इति दीर्घः यः धातुः वर्तते सः तुदादिगणे पठितः वर्तते, यस्य स्वरूपं भवति तत्र नुवति नुवतः नुवन्ति इति रूपं तस्य चलति। एवं भूता तत्र अनेके धातवः णुस्तवने एव वर्तते सः दीर्घान्तः नुवति नुवतः नुवन्ति इति रूपं चलति। एकः णु स्तुतौ इति वर्तते, यद् उभौ अपि धातु स्तुत्यर्थकौ एव वर्तेते। तत्र नौति नुतः एवं रूपेण तस्य अदादिगणे पाठः वर्तते। अत्र ननु णु धातुषु पठितः इत्यस्य किं तात्पर्यम्? एतस्य तात्पर्यम् इत्थं वर्तते यत् अचिष्णु धातु भ्रुवामौ इत्यत्र तत्र नहीं एवं नास्ति, तत्र धातुपाठे णु इति पठितः तस्य सारूप्यं नु इत्यत्र न भवितुमर्हति। अतः एतस्य ग्रहणं कथं स्यात् इति णु स्तवने इति धातु विषये अविचार्यैव अत्र पूर्वपक्षिणा केनचित् एवं प्रश्नः कृतः। कैयटः एतस्य विषये समदधाति स्वयमेव नैष दोषः प्रयोगे नु शब्द एव धातुः तेन चास्य सारूप्यमेव अस्ति। वस्तुतः धातु पाठे णु स्तुतौ इति यथा पूर्वमस्माभिः उक्तम्, अथ च णु दीर्घान्तः तत्र स्तवने अर्थे वर्तते। एवं रीत्या धातुद्वयस्य तादृशः पाठः तत्र णुपदेशौ एतौ धातु वर्तेते। नु इति अथवा णु इति एवं रूपेण नकारादि कश्चन धातु धातुपाठे नास्ति। णु इति णोपदेशः एव णुस्तुतौ णुस्तवने इति धातुद्वयस्य पाठः तत्प्रकरणे वर्तते। किन्तु अत्र अयं विचारः कथं वर्तते एतस्यापि समाधानं भविष्यति। प्रयोगे नु शब्द धातुः तेन चास्य सारूप्यम् अस्ति। प्रयोगे नु शब्दः एव प्रयोग विषये वर्तते, तर्हि प्रयोग विषये एतस्य धातोः सत्त्वात् तस्य स्वरूपम् अत्र भवितुमर्हति। यद्यपि चायं सानुबन्धकः नकारः अनुबन्धः वर्तते सानुबन्धः, तथापि धातुषु अननुबन्धक परिभाषा। तो सानुबन्धकस्य ग्रहणे न निरनुबन्धकस्य ग्रहणम् इति परिभाषायाः धातु विषये प्रयोगः न भवति इति कैश्चित् पदेन काचन अरुचिः सूच्यते। अर्थात् इयं परिभाषा सर्वत्र न प्रवर्तते इत्यर्थः, क्वचित् तथा भवितुमर्हति। अथवा उपलक्षणार्थमिदम्, अर्थात् एतस्य बोधकः भवति, यः दीर्घः तस्य बोधकः भवति।
उच्चरितः ह्रस्वः बोधकः ह्रस्वस्यापि भवति दीर्घस्यापि भवति अथवा उपलक्षणार्थम इदं तेन स्थाणु वेणु इत्युदाहरणम् एतस्य भवितुमर्हति अथवेत्यनेन इति विषये तत्र नागेशः एतस्य प्रतिपादनं विदधाति अयम् अभ्युच्चयः अर्थात केवलं स्वतर्कं स्थापयितुम् एवं भूतः कथमपि तथा स्वीकारः वास्तविकं तत्र स्वरूपं नास्ति इत्यर्थः अर्थात अरुचिः सूच्यते कश्चित् इत्यनेन अथवा इत्यनेन अतएव तत्र उच्यते अयम् अभ्युच्य प्रागुक्तरीत्या सामंजस्यात् प्रागुक्तर अर्थात उक्त पूर्व रीत्या तत्र प्रतिपादनेन सामंजस्य सत्त्वा तत्र तथा विचारः अथवा इत्यादिना नास्ति अथवा इत्यादिना तत्र तस्मिन् अथवा इति कथनेन कथितस्य सिद्धान्तस्य विषये तत्र अरुचिः सूच्यते किंचैवं श्नु ग्रहणस्य ज्ञापकत्व पर भाष्यासंगति श्नु इत्यत्र सूत्रे श्नु यत्र चिष्णु धातु भवार्विवांग इत्यत्र श्नु इत्यस्य ग्रहणं वर्तते तो श्नु इति ग्रहणस्य ज्ञापकत्व पर यद् भाष्यं वर्तस्य भाष्यकथनस्य अपि संगति स्यात् तृष्णु इत्यत्र उमगापत्तिः तु वर्णान्त धात्वङ्गस्य इति मत्वा अत्र भवति एवं भूतः विचारः अत्र दत्तः अत्र एतस्मिन् सूत्रे भूयान् विचारः वर्तते तो हि अद्य समयः सञ्जातः अतः अत्रैव विरम्यते पुनः एतस्मिन् विषये विचारः भविष्यति सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।